तस्मै गजाननाय समर्पयामि अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं वरेशेखरं माधवं गोपीनावल्लभं जानकी रामचन्द्रं भजे। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे। मंगलमूर्ति गणपति बप्पा। ओम यज्ञेन यज्ञमोजयन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहराकं महिमानस्य जन्म यत्र पूर्वे साध्याः सन्ति देवाः। ओम राजाधिराजाय प्रसंयसाहिने नमो वयं वै श्रवणाय गुरुमहे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ओम स्वस्ति साम्राज्यं भौज्यौ स्वराज्यं वैराज्यं मानवे राज्यं महाराज्यमाधिपत्यमयौ समन्तपर्या ईस्यात् सार्वभौमः सार्वायुषां दादापरार्थात् दिव्यै समुद्रपर्यन्ताया एकरा इति तदप्तेश श्लोकोऽभिगीतो मरुतः परिवेष्टारो मरुत्तस्यावसङ्गृहे आवीक्षितस्य कामप्रेर्विश्वे देवाः सभासद इति। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ओम महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। पार्थिव सिद्धिविनायक देवताभ्यो नमः। मंत्र पुष्पांजलिं समर्पयामि नमस्करोमि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ते प्रदक्षिणपदे भवे। नमस्कर्महितार्थाय जगदाधारहेतवे साष्टाङ्गोऽयं प्रणामस्ते प्रयत्नेन मया कृता। आवाहनं न जानामि तवार्चनं पूजां चैव न जानामि क्षम्यतां परमेश्वर। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तु मे। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कान्यभावेन रक्ष रक्ष परमेश्वर। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगता सुखसंवृद्धिः पुण्यश्च रूपं देहि जयं देहि यशो देहि द्विषो देहि पुत्रान् देहि धनं देहि सर्वान् कामांश्च देहि मे। यस्य स्मृत्याचरा मोक्षादव पूजा क्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतं मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासि लोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकं। न ते तराति भीकरं नवोदितार्क भास्वरं न मत्सुरारिनिर्धरं न तातिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्य कुञ्जरं दरेतरोदरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरं तनोक्ति भाजनं पुरारि पूर्वनन्दनं सुरारि गर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्त कात्मजम्
అచింత్య రూపమంతహీనమంతరాయ కృంతనం హృదంతరే నిరంతరం వసంతమేవ యోగినాం తమేకదంతమేవ తం విచింతయామి సంతతం మహాగణేశ పంచరత్న మాదరేణ యోన్వహం ప్రగల్పది ప్రభాతకే హృది స్మరం గణేశ్వరం అరోగతామదోషతాం సుసాహితీం సుపుత్రతాం సమాహితాయురష్టభూతి మధుపైతి సోచిరాత్ నమామి తం వినాయకం నమామి తం వినాయకం నమామి తం వినాయకం నమామి తం వినాయకం పార్థివ సిద్ధి వినాయక దేవతాభ్యో నమః ప్రార్థనాం సమర్పయామి నమస్కరోమి మంగళమూర్తి గణపతి బప్పా. Subscribe to Midday India. Get direct notifications on all our videos by clicking on the bell icon.